नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायद समुद्धृतः 31तमः श्लोकः अहमत्र पठामि। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वधा वर्तमानोऽपि स योगी मयि वर्तते। अथ श्लोकस्य पदच्छेदः। सर्वभूतस्थितं यः मां भजति एकत्वम् आस्थितः सर्वथा वर्तमानः अपि सः योगी मयि वर्तते। अनन्तरम् अन्वयः। यः एकत्वम् आस्थितः सर्वभूतस्थितं मां भजति सः योगी सर्वथा वर्तमानः अपि मयि वर्तते। अन्ते आशयश्च। यः सर्वचराचरेषु परमात्मानं मां पश्यति सर्वचराचरान् मयि च पश्यति तस्य मां मम तम् अपि कदापि न नश्यति इति श्लोकस्य आशयः। धन्यवादः।